अध्याय 9 भाग 1 श्लोक क्रमांक 17 तक का पठन। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूचवे ज्ञानं विज्ञानसहितं यद् ज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमन् धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धानः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्यु संसारवर्त्मनि। मया तत्मिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न याहं तेष्वस्थितः। नया मत्स्थानि भूतानि पश्य मे योगेश्वरम्। भूतभुन्न च भूतस्थो ममात्मा भूतभावनाः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात्। न च मान्तानि कर्माणि निबध्यन्ति धनञ्जय। उदासीनदासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानीशं तनुमाश्रितं। परं भावमजानन्तो मम भूतं महेश्वरम्। मेघासामोघकर्माणो मोघज्ञानविचेतसः। राक्षसी मासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थदेवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या
नित्ययुक्त उपासते। ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते। एकत्वेन पृथगत्वेन बहुधा विश्वतो मुखम्। अहं कतूरहं यज्ञस्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम्। पीताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्कार रुक्षां यजुरेव च।